भाषा शिक्षण में आपका हार्दिक स्वागत है। पिछले पाठ में हमने कई अव्ययों के बारे में जानकारी प्राप्त की। इस पाठ में भी 2-3 अव्यय और 2-3 क्रियापद के बारे में जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। पूर्वतन पाठे वयम् इति विषये अभ्यासं कृतवन्तः। भवन्तः ज्ञातवन्तः किल? वाक्यानि वक्तुं शक्नुवन्ति किल? का वदति? साधयतु अथवा विनश्यतु इति गान्धी महोदयः उक्तवान्। उत्तमम्। शरीरमाद्यं खलु धर्मसाधनम् इति कालिदासः उक्तवान्। उत्तमम्। स्वराज्यं जन्मसिद्ध अधिकारः इति तिलकः उक्तवान्। उत्तमम्। अन्यः कः वदति? एकाग्रतया पठतु इति मम माता सर्वदा उक्तवती। एतदेव वाक्यं वयं परिवर्तनं कृत्वा वक्तुं शक्नुमः। यथा एकाग्रतया पठतु इति माता उक्तवती। माता उक्तवती यत् एकाग्रतया पठतु। द्वारं पिदधातु इति शिक्षकः उक्तवान्। शिक्षकः उक्तवान् यत् द्वारं पिदधातु। संस्कृतं वदतु इति अहं वदामि। अहं वदामि यत् संस्कृतं पठतु। अहं वदामि यत् संस्कृतं वदन्तु। दीपं ज्वालयतु इति सेवकः वदति। सेवकः वदति यत् दीपं ज्वालयतु। उष्णं जलं पिबतु इति वैद्यः वदति। वैद्यः वदति यत् उष्णजलं पिबतु। यत् इति विषये ज्ञातवन्तः वा? इदानीम् एकम् अभ्यासं कुर्मः। अहम् इति उपयोगं कृत्वा वाक्यं वदामि। भवन्तः परिवर्तनं कुर्वन्ति? उदाहरणार्थं सः अप्रयोजकः इति पिता चिन्तयति। पिता चिन्तयति यत् सः अप्रयोजकः। वदन्ति वा? कष्टम् अस्ति इति अधिकारी वदति। सत्यं वद इति गुरुः शिष्यं वदति। न शक्नोमि इति कृपया न वदतु। कृपया न वदतु यत् न शक्नोमि। गृहपाठम् आनयतु इति शिक्षिका वदति। धैर्यं सर्वत्र साधनम् इति ज्येष्ठाः वदन्ति। दानं करोतु इति माता उक्तवती। फलं खादतु इति वैद्यः उक्तवान्। अहं श्रान्ता इति लता उक्तवती। इदानीं भवन्तः इति परिवर्तनं कृत्वा एकैकं वाक्यं वदन्ति वा? वदतु। उपनिषत् वदति यत् सत्यं वद धर्मं चर।
माता वदति यत् कोलाहलः मास्तु। उत्तमम्। माता वदति यत् क्रियाशीलः भवतु। बहु उत्तमम्। माता वदति यत् शुभं भूयात्। पितामही वदति यत् पादं प्रक्षालयतु। अब आप समझ गए होंगे कि हिंदी में जहाँ की शब्द का उपयोग किया जाता है वहाँ संस्कृत में यत् शब्द का उपयोग किया जाता है। पूर्वतन पाठे वयम् अपि इत्यस्य अभ्यासं कृतवन्तः। स्मरन्ति किल? अहम् एकम् उदाहरणं वदामि। अहं चलनचित्रं पश्यामि। अभिषेकः अपि चलनचित्रं पश्यति। युवकः दूरदर्शनं पश्यति। अहमपि दूरदर्शनं पश्यामि। शिक्षकः विद्यालयं गच्छति। अहमपि विद्यालयं गच्छामि। इदानीं वयम् एकम् अभ्यासं कुर्मः। अहम् एकं वाक्यं वदामि, भवन्तः अपि योजयित्वा वाक्यं वदन्ति वा? बालकः शालां गच्छति, भवन्तः अहमपि शालां गच्छामि इति वदन्ति। ज्ञातम्? बालकः शालां गच्छति। अहं चायं पिबामि। सः गीतं गायति। माता दूरदर्शनं पश्यति। रोगी चिकित्सालयं गच्छति। अहं देशसेवां करोमि। इसका अर्थ तो आप जान ही गए होंगे। मम नाम नागराजः। अहं शिक्षकः अस्मि। अहं शिक्षकः अस्मि। अहं युवकः अस्मि। अहं युवकः अस्मि। अहं देशभक्तः अस्मि। इदानीं भवन्तः एकैकं वाक्यं वदन्ति वा? कः वदति? अहं दैवभक्तः अस्मि। उत्तमम्। अहं क्रीडापटुः अस्मि। उत्तमम्। अहं बुद्धिमान् अस्मि। अहं गायिका अस्मि। बहु उत्तमम्। अहं रचयित्री अस्मि। अहं ब्रह्मास्मि। समीचीनम्। भवन्तः अस्मि इत्यस्य विषये किञ्चित् ज्ञातवन्तः। इदानीं वयम् एकम् अभ्यासं कुर्मः। कृष्णफलके कतिचन शब्दाः सन्ति। तस्य उपयोगं कृत्वा भवन्तः वाक्यानि रचयन्ति। अहं वैद्यः अस्मि। रचयन्ति? रचयन्तु। वदन्तु। बहु उत्तमम्। इदानीम् अन्यम् एकम् अभ्यासं कुर्मः। अहं वाक्यं वदामि, भवन्तः परिवर्तनं कृत्वा वदन्ति। यथा
अहम यम पृच्छामि सः एव वदतु। अस्तु वा? भवान् शिक्षकः अस्ति। अहं शिक्षकः अस्मि। भवान् मूर्खः अस्ति। अहं मूर्खः नास्मि। भवान् चित्रकारः अस्ति। अहं चित्रकारः अस्मि। भवती दुष्टा अस्ति। अहं दुष्टा न अस्मि। बहु समीचीनम्। अब आप लोग समझ गए होंगे कि मैं हूं इस अर्थ में अस्मि क्रियापद का उपयोग किया जाता है, जैसे अहम अरुणा अस्मि। अहम नायकः अस्मि। वयं नायकाः स्मः। अहम देशभक्तः अस्मि। वयं देशभक्ताः स्मः। अस्मि एकवचने, स्मः बहुवचने। इदानीं वयम् एकम् अभ्यासं कुर्मः वा? अहं भारतीयः अस्मि। वयं भारतीयाः स्मः। अहं सज्जनः अस्मि। अहं सन्तुष्टः अस्मि। अहं गायकः अस्मि। अहं वैद्यः अस्मि। बहु उत्तमम्। अस्मि का बहुवचन है स्मः, जिसका अर्थ है हम हैं। अब हम एक दृश्य देखेंगे जिसमें अस्मि और स्मः इन क्रियापदों का उपयोग किया गया है। हरि ओम्। हरिः ओम्। श्रीधरः खलु? आम्। अहं ललितकुमारः वदामि। अहो, ललितकुमारः कुतः वदति? अहं भोपालतः वदामि। भवान् इदानीं कुत्र अस्ति? अहं बेङ्गलूरुनगरे एव अस्मि। बेङ्गलूरुनगरे कुत्र अस्ति? गिरिनगरे एव अस्मि। तन्नाम गृहे एव अस्ति। गृहतः प्रस्थितवान्, मार्गे अस्मि। एवं भवन्तः सर्वे कथं सन्ति? वयं सर्वे कुशलिनः। भवन्तः? वयं सर्वे कुशलिनः स्मः। एवं, कः विशेषः? विशेषः कोऽपि नास्ति। कुशलवार्तां ज्ञातुमेव दूरभाषां कृतवान्। एवं, धन्यवादः। नमो नमः। चाकलेहः चाकलेहम् इच्छन्ति? अत्र का इच्छति? यदि चाकलेहम् इच्छति तर्हि अत्र आगच्छतु। यदि अहं तत्र आगच्छामि भवान् ददाति वा? आम्, अवश्यं ददामि। धन्यवादः। स्वागतम्। फलम् इच्छन्ति? कः फलम् इच्छति? यदि फलम् इच्छति तर्हि अत्र आगच्छतु। यदि अहम् अत्रैव भवामि तर्हि तत् फलं न ददाति वा? न ददामि। यदि फलम् आवश्यकं तर्हि अत्र आगच्छतु। स्वीकरोतु। धन्यवादः। स्वागतम्। पिपासा अस्ति वा? पिपासा नास्ति? कस्य पिपासा अस्ति? भवतः पिपासा अस्ति? यदि पिपासा अस्ति तर्हि जलं पिबतु। आगच्छतु। स्वीकरोतु। स्वागतम्। यदि व्याघ्रः आगच्छति तर्हि भवान् किं करोति? यदि व्याघ्रः आगच्छति तर्हि अहं व्याघ्रं ताडयामि। बहु समीचीनं। भवान् किं करोति? यदि व्याघ्रः आगच्छति तर्हि अहं तत्रैव उपविशामि। भवान् किं करोति?
यदि व्याघ्रः आगच्छति तदा अहं धावामि। यदि व्याघ्रः आगच्छति तर्हि अहं धावामि। उत्तमं। भवान् किं करोति? यदि व्याघ्रः आगच्छति तर्हि अहं तत्र शवासनं करोमि। भवती किं करोति? यदि व्याघ्रः आगच्छति तर्हि अहं गीतं गायामि। भवती किं करोति? यदि व्याघ्रः आगच्छति तर्हि अहं सुभाषितं श्रावयामि। बहु समीचीनम्। अहं यदि विदेशं गच्छामि तर्हि धनं सम्पादयामि। भवान् किं करोति? अहं प्रसिद्धक्षेत्रं पश्यामि। अन्यः कः वदति? यदि अहं विदेशं गच्छामि तर्हि अहं संस्कृतप्रचारं करोमि। बहु उत्तमम्। यदि अहं विदेशं गच्छामि तर्हि अहम् अटामि। बहु समीचीनम्। यदि अहं विदेशं गच्छामि तर्हि किमपि ग्रामं पश्यामि। समीचीनम्। यदि अहं विदेशं गच्छामि तर्हि अहम् उन्नत अध्ययनं करोमि। समीचीनम्। यदि अहं विदेशं गच्छामि तर्हि अहं तत्र जनानां संस्कृतं पाठयामि। यदि गृहे माता तर्जयति तर्हि भवन्तः किं कुर्वन्ति? यदि माता तर्जयति तर्हि अहं पितरम् आश्रयामि। समीचीनम्। अहं वाक्यद्वयं वदामि। भवन्तः यदि तर्हि योजयन्ति। उदाहरणार्थम् अहं वदामि, धनम् अस्ति ददातु। यदि धनम् अस्ति तर्हि ददातु। दूरदर्शनम् अस्ति प्रवर्तयतु। यदि दूरदर्शनम् अस्ति तर्हि प्रवर्तयतु। अहं वाक्यानि वदामि, भवन्तः परिवर्तनं कुर्वन्ति? वृष्टिः भवति, सस्यानि आरोपयतु। यदि वृष्टिः भवति तर्हि सस्यानि आरोपयतु। परीक्षा आगच्छति, सम्यक् पठति। यदि परीक्षा आगच्छति तर्हि सम्यक् पठति। जलम् अस्ति, स्नानं करोति। यदि जलम् अस्ति तर्हि स्नानं करोति। प्रवासं करोमि, ज्ञानं सम्पादयामि। यदि प्रवासं करोमि तर्हि ज्ञानं सम्पादयामि। शान्तिम् इच्छामि, भगवद्गीतां पठामि। यदि शान्तिम् इच्छामि तर्हि भगवद्गीतां पठामि। ज्ञानम् इच्छति, वेदं पठतु। यदि ज्ञानम् इच्छति तर्हि वेदं पठतु। देशसेवां करोति, सन्तोषः भवति। यदि देशसेवां करोति तर्हि सन्तोषः भवति। उत्तमा लेखनी अस्ति, मम कृते ददातु। यदि उत्तमा लेखनी अस्ति तर्हि मम कृते ददातु। संस्कृतं पठति, आनन्दः भवति। यदि संस्कृतं पठति तर्हि आनन्दः भवति। उत्तमम्। यदि तो इस अर्थ में यदि तर्हि इन अव्ययों का उपयोग किया जाता है। इसके बारे में पर्याप्त अभ्यास भी आपने देखा। वयम् इदानीम् एकं सुभाषितं शृणुमः। अमन्त्रमक्षरं नास्ति, नास्ति मूलमनौषधम्। अयोग्यः पुरुषो नास्ति, योजकस्तत्र दुर्लभः। योजकस्तत्र दुर्लभः। अमन्त्रमक्षरं नास्ति, नास्ति मूलमनौ
औषधम् अयोग्यः पुरुषो नास्ति योजकस्तत्र दुर्लभः। वयम इदानीम् एकं सुभाषितं श्रुतवन्तः। तस्य अर्थः एवमस्ति। वर्णमालायां बहूनि अक्षराणि सन्ति। तादृशम् एकम् अपि अक्षरं नास्ति मंत्राय उपयोगः न भवति इति। एवमेव प्रपञ्चे बहु मूलानि सन्ति। तादृशम् एकमपि मूलं नास्ति औषधाय योग्यं न इति। एवमेव प्रपञ्चे बहुजनाः सन्ति। ते सर्वे अयोग्याः न। यदि कश्चन योजकः मिलति तर्हि ते सर्वे योग्याः भवितुम् अर्हन्ति। इस सुभाषित का अर्थ है, मंत्र बनने के लिए अयोग्य अक्षर कोई भी नहीं है। कोई भी जड़ी बूटी ऐसी नहीं है जिसे कोई औषध न बन सके, और दुनिया में सर्वथा अयोग्य व्यक्ति कोई भी नहीं है। लेकिन इन तीनों का भी अच्छी तरह से जोड़ने वाला चाहिए, जो दुर्लभ है। अहम इदानीम् एकां कथां वदामि। सर्वे सावधानेन शृण्वन्तु। एकम् अरण्यम् अस्ति। अरण्ये एकः सन्यासी अस्ति। सः प्रतिदिनं भिक्षायाचनं कृत्वा जीवनं करोति। तस्य हस्ते एकं सुवर्णकङ्कणम् अस्ति। सः चिन्तयति, सुवर्णकङ्कणस्य दानं करोमि इति। सः एकस्मिन् दिने जनान् आह्वयति, घोषणां करोति। बहवः जनाः सम्मिलिताः भवन्ति। तदा सन्यासी घोषयति, अहम् अत्यन्तं निर्धनाय सुवर्णकङ्कणं ददामि। अत्र कः निर्धनः अस्ति इति। तदा बहवः जनाः अहं निर्धनः इति सन्यासी समीपम् आगच्छन्ति। परन्तु सन्यासी कस्मै अपि सुवर्णकङ्कणं न ददाति। एकस्मिन् दिने तस्य देशस्य महाराजः तेन मार्गेण आगच्छति। सः सन्यासी वचनं शृणोति। सः सन्यासी आश्रमं गच्छति। सन्यासी महाराजं समीपम् आह्वयति। सुवर्णकङ्कणं महाराजाय ददाति। सः सन्यासिनं पृच्छति, किं भो, अहं महाराजा अस्मि। मम समीपे प्रभूतम् ऐश्वर्यम् अस्ति, बहु धनम् अस्ति, परन्तु भवान् मम कृते किमर्थं सुवर्णकङ्कणं ददाति इति। तदा सन्यासी वदति, यस्य आशा अधिकम् अस्ति तस्मै एव अहं सुवर्णकङ्कणं ददामि। यद्यपि भवान् महाराजः अस्ति, तथापि भवतः आशा अधिका अस्ति।
भवतः इच्छा अस्ति अहम् अन्यस्य राज्यस्य उपरि आक्रमणं करोमि, जयं सम्पादयामि, इतोपि अधिकम् ऐश्वर्यं सम्पादयामि इति। अतः भवान् निर्धनः एव। अतः अहम् एतद् सुवर्णकङ्कणं भवते दातुम् इच्छामि। सन्यासिनः वचनं श्रुत्वा महाराजस्य ज्ञानोदयः भवति। सः लज्जया स्वराज्यं प्रति गमिष्यति। कथायाः अर्थः ज्ञातः किल? धन्यवादः। नमो नमः।